मन्नाथ श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरु मदात्मा सर्वभूतानां तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। परमादरणीयाः अस्माकम् अस्य सत्रस्य अध्यक्षाः बहु विशेषणविशिष्टाः वैदिक गणस्य श्लोकशल्य चिकित्सा विभागाध्यक्षपदलङ्कुर्वाणाः पंडित विष्णुकान्त शुक्ल महाभागाः। इतः परम् अस्य सत्रस्य मुख्य वक्तारः भारतीय प्रज्ञा चिन्तन प्रसारणशीलाः नारदादि विविध पुरस्कारैः सभाजिताः परम वैयाकरण धौरेयाः स्निग्ध कुञ्जी मूर्धजाः छात्र कल्याण निरताः वात्सल्य रसोदितान्तःकरणाः वात्सल्य मूर्तयः विदित वेदितव्याः शब्द विद्या संकाय प्रमुखाः संस्कृत विभागाध्यक्षाश्च नैकशास्त्रेषु कृतभूरि परिश्रमाः विदित वेदितव्याः आचार्य धर्मदत्त चतुर्वेदी महाभागाः तेषाम् अंग्रिमूले साष्टांग प्रणतिं विनिवेद्य तान् प्रति कृतज्ञताम् आविष्करोमि। तदनु ज्योतिषशास्त्रे कृतभूरि परिश्रमाः वैदिक गण संस्थापकाः सत्रस्याश्च समायोजकाः श्रीमन्तः वत्सदेशराज महाभागाः प्रणम्याः धन्यवादयोग्याश्च। यथा सत्रोऽयं संस्कृत शिक्षक दिवसम् आलक्ष्य प्रवर्तते इति विदितमस्ति। अतः अहं कालम् अनतिक्रम्यैव आचार्यान् अनुरुन्धे यत् स्वीयम् उद्बोधनेन अस्मान् अनुगृह्णन्तु इति। धन्यवादः। विबुध निवह नेत्री अरे विबुध निवह नेत्री पूर्तिरानंद सिंधो सतत मुदित संवित ज्ञान सारा विशोका सकल कलित लोका अरे सकल कलित लोका लोकदा लोकमान्या तिरयतु तरला शाह शारदा मंत्र मूर्ति तिरयतु तरला शाह शारदा मंत्र मूर्ति सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयं नुमः। सच्छायः अरे सच्छायः स्थिर धर्म मूल बलया पुण्याल बाल स्थितिर धीर विद्या करुणाम्भशाहि बिलशत विस्तीर्ण शाखान्वितः संतोषोज्वल पल्लवः अरे संतोषोज्वल पल्लवः शुचियसा पुष्पः सदा सत्फलः सर्वाशा परिपूरको विजयते श्री बुद्ध कल्पद्रुमः श्री बुद्ध कल्पद्रुमः। श्री काशी विश्वनाथान्नपूर्णाभ्यां नमः। अद्य डॉक्टर सर्वपल्ली राधाकृष्णन महाभागेन समुद्घोषित संस्कृत शिक्षक दिवसेस्मिन् वैदिक गण मंचेन प्रशस्तेन अधि भारतं तावत् सर्वत्र गुंजायमानेन वेद घोष निर्घोष पूर्वकं तावत् अने समायोज्यमानेस्मिन् शिक्षक दिवस सत्रे
अध्यक्ष पदम अलंकुर्वाणाः परम सम्मान्याः विद्वद्वरेण्याः विष्णुकांत शुक्ल महोदयाः तथैव अस्य वैदिक गण मंचस्य तावत् संचालकाः प्रबंधकाः अल्पीयसापि तावत् वयसा कियन्तं भारं तावत् वहमानाः कियन्तं भारं पुरा निर्व्यूढयन्तश्च साम्प्रतं नैकेषां विदुषां तावत् ग्रन्थान् सम्पादितान् प्रकाशयन्तः नैक संस्कृत संवर्धक कार्यक्रमान् समायोजयन्तः वयसा लघवोऽपि सन्तः तावत् प्रेयांसः अतिशयेन श्री देशराज शर्म वत्स महोदयाः तथैव भवन्तः एकनाथ पौडेल एक नारायण पौडेल एक नारायण पौडेल हाँ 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 तथैव तावत् मंच संचालकाः अरे किं कथयामि पौडेल साम्प्रतं भारतवर्षे सम्पूर्णमपि संस्कृत प्रमुखं नेपाल देशं पौडेल पदवाच्याः एतादृशाः अनेके तावत् संस्कृतं मण्डयन्तः विमर्शयन्तः प्रचारयन्तः साधयन्तः वर्तन्ते तेष्वेव अन्यतमः तावत् एक नारायण पौडेल महोदयाः अस्य सत्रस्य संचालकाः अन्ये संस्कृतानुरागिणः सभ्याः सहृदयाश्च विलम्बः कश्चन संजातः व्याख्यानस्य आरंभे यतो हि तत्र तकनीकी प्रक्रियायां कश्चित् समयः अस्माभिः अतिवाहितः एवं श्रेयांसि बहुविघ्नानि तथापि तावत् निर्विघ्नं व्याख्यानविदं जायमानमास्ते समुपस्थितानां संस्कृत विद्वद्धौरेयाणां समक्षं यत्किंचित् अहं तावत् विनिवेदयामि तद् भवन्तः तावत् संस्कृत शिक्षा प्रसादोपमं किंचित् तावत् ग्रहीष्यन्ति तत् तावत् कीदृशमपि भवतु कटु भवतु त्यक्तं भवतु कीदृशमपि तावत् भवतु सत्यं भवतु अप्रियं प्रियं वा भवतु सर्वविधं जायते भवन्तः जानन्ते हो एतादृश्याः काश्चन परिस्थितयः साम्प्रतं वर्तन्ते यत्र किमपि तावत् वक्तव्यं भवत्येव अस्माभिः तत्र कदाचित् स्वकीयाः दोषाः अपि तावत् उद्घाटनीयाः भवन्ति अरे नैकानि प्रशस्तानि भूयांसि सहस्राधिकानि तावत् समुदाहरणानि तादृशानि संस्कृत साहित्ये तावत् वर्तन्ते तराम यैः अस्माकं पूर्वजैः स्वकीया दोषाः उद्घाटिताः दोषोद्घाटनेन प्रायश्चित्तं वर्तते तर्हि वस्तुतः यदि उच्यते अस्माभिः तर्हि साम्प्रतं विश्व शिक्षा क्षेत्रे संस्कृत शिक्षैव तावत् एका एतादृशी प्रधाना कापि शिक्षा या मूलभूता सर्ववाङ्मयस्य स्रोतोभूता एवं च सर्वस्यापि सर्वैरपि साहित्यकारैः आदिकालतः तावत् सोदाहरणं सविवेचनं प्रशंसिता तावत् वर्तते यदि विश्ववर्णीया विश्व संस्कृति वर्णीया तावत् जीवन परिष्कारिका
एवं च विश्व संदेश वाहिका विश्वैक्य प्रतिष्ठापिका यदि वर्ते कापि शिक्षा विश्वस्मिन्नपि विश्वे तर्हि सा संस्कृत शिक्षा एव वर्तते तराम एवं तत्र कापि संशयः नास्ति। कुत एतत् भवन्तः जिज्ञासन्ते तमाम, भवन्तः जिज्ञासन्ते तमाम। अरे एते संस्कृतज्ञाः सन्ति, संस्कृतज्ञाः तावत् स्वभाषां स्वसाहित्यं स्ववाङ्मयं यो न तावत् प्रशंसन्ति, अन्येषां वाङ्मयान्तरं कथं ते प्रशंसन्ति। एवं कदाचित् तावत् जिज्ञासन्तां नाम तावत् केचन, तर्हि भवन्तः जानन्तु यत् इयं संवाद रूपा विचाराणाम् आदान प्रदान क्षमा केवलं भाषा नास्ति। संस्कृत भाषा नाम तावत् विश्ववाङ्मयम् अहं कथयामि। संस्कृत भाषा नाम विश्व संस्कृतिः, सा संस्कृतिः प्रथमा विश्ववारा इति तावत् वेदोक्तं वचः वर्तते। अर्थात् विश्ववर्णीया संस्कृतिः वर्तते संस्कृत भाषायां वर्तते। तर्हि विश्व संस्कृति वर्णीया या विश्व संस्कृति वर्णीयं तावत् संस्कृतं संस्कृत वाङ्मयम् एव अस्माभिः स्वीकार्यम्। संस्कृत वाङ्मयाध्ययन मन्तरेण, संस्कृत वाङ्मयाध्ययन मन्तरेण अस्माकं जीवनं मित्राणि बन्धवः अपूर्णमेव वर्तते। यदि केनापि विश्वमानवेन स्वोद्घोषं वच्मि, यदि केनापि विश्वमानवेन तावत् संस्कृत भाषा तथा तस्याः साहित्यं न वेद्यते तर्हि तस्य जीवनं पुरुषार्थक्षमं कदापि भवितुं नार्हति। संस्कृत भाषा साहित्यमेव जीवनं परिष्कुरुते। संस्कृत भाषाध्ययने नैव तावत् अस्माभिः ब्रह्मांडं जगत् तावत् ज्ञातुं शक्यते। नक्षत्र विज्ञानम्, अंतरिक्ष विज्ञानम्, रसा तावत् पृथ्वी विज्ञानम् एवं च भौतिक विज्ञानम् अस्माभिः शिल्पशास्त्रम्, अर्थशास्त्रम्, नीतिशास्त्रम्, भूगोलादिकं सम्पूर्णमपि ऐतिह्यं तावत् संस्कृत मन्त्रेण केनापि ज्ञातुं न शक्यते। अतः वेदानाम् अध्ययनम् अत्यन्तम् आवश्यकं वर्तते। वेदोऽखिलो धर्ममूलम् इत्युक्तम् अस्ति, अर्थात् धर्ममूलं तावत् वेदः एव अस्ति। वेदानां यदि ज्ञानं नास्ति तर्हि भवतां जीवनम् अशुद्धम् अस्ति, भवतां जीवनम् अपूर्णम् अस्ति। आचारहीनं न पुनन्ति वेदाः यद्यप्यधीता सह सद्रंगैः। यदि भवद्भिः तावत् वेदाद्यङ्गानि तावत् पठितानि, यदि भवद्भिः तावत् आचारः न प्रसादितः, आचारः न परिपालितः महोदयः, सदाचारः न सेवितः असेव्यत, सदाचारः न सेव्यत यदि भवद्भिः, तदा तावत् भवतां जीवनम् अपवित्रम्, अशुद्धं, विकृतं, पुरुषार्थहीनं तावत् जायते। अतः वेदशास्त्रं विना तावत् वेदशास्त्राध्ययनं मन्त्रेण तावत् अस्माकीनं जीवनं तावत् अपूर्णमेव वर्तते। अतः वेदाः एव तावत् सृष्टिकर्तारः, वेदाः एव प्राणिविज्ञान रूपाः, वेदाः एव अस्माकं तावत् आत्म प्राण जीव तत्त्वोद्घाटकाः वेदाः एव वर्तन्ते। वेदानाम् अध्ययनेन विना कस्यापि वाङ्मयस्य अध्ययनं कदापि सफलं भवितुं नार्हति। कस्याश्चिदपि भाषायाः वाङ्मयं कथं न स्यात्, यतोहि मूलभूताः तावत् वेदाः एव वर्तन्ते। अतः वेदानाम् अध्ययनं सम्पूर्णेऽपि भारते प्रत्येकं शिक्षा पाठ्यक्रमे निवेशनीयं वर्तते। वेदाध्ययन मन्त्रेणैव अद्य तावत् भ्रष्टाचारः, असदाचारः
तावत् दुरितानि च प्रतिदिनं तावत् वर्धन्ते तमाम। वेदाः यदि उपेक्षन्ते अस्माभिः तर्हि अस्माभिः तावत् स्वकीया उन्नतिः तावत् उपेक्षते, स्वकीया स्वर्गतिः तावत् अस्माभिः तावत् उपेक्षते। अतः वेदाध्ययनेनैव तावत् मोक्ष प्राप्तिः भवितुमर्हति, पुरुषार्थ प्राप्तिः भवितुमर्हति। अतः अवश्यमेव तावत् वेदाध्ययनं तत्र भवद् अस्माभिः तावत् अवश्यमेव करणीयम्, अन्यथा एतत् जीवनं तावत् अस्माकं अपूर्णमेव स्यात्। वेदाध्ययनेनैव जीवात्म परमात्मनोरैक्यं साधयितुं शक्यते। अर्थात यदि वेदाध्ययनम् अस्माभिः क्रियते तदैव तावत् जीवात्म परमात्मनोः ऐक्यम् अस्माभिः साधयितुं शक्यते। यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते। अर्थात कथनस्य मम तात्पर्यं यत् ये केचिदपि यावन्तोपि बन्धवा विश्वस्मिन्नपि विश्वे वर्तन्ते, यावन्तोपि जनाः वर्तन्ते ते अस्माकं बन्धवा एव सन्ति। तेषाम् आत्मा स्वकीय आत्मा एव वर्तते। तत्र अस्मासु कोऽपि तावत् भेदभावः न वर्तते। न कोऽपि दाक्षिणात्या, न कोऽपि पौर्वात्या, न कोऽपि तावत् औत्तरेय, सर्वे एकाकिनः सन्ति। एकस्मिन् मञ्चे एव तावत् एकस्यैव परम तत्त्वस्य सन्ततिरूपाः वयं वर्तामहे। एतादृशी बुद्धि तावत् संस्कृत साहित्येन संस्कृताध्यात्म साहित्येन तावत् क्रियते। येन तावत् विश्वस्य सर्व प्राणिनः तावत् ऐक्य सूत्रे तावत् बध्नाति। एवं च अतः ईशावास्यमिदं सर्वं यत् किंचित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मागृधः कस्य शुद्धनम्। इदं तावत् शिक्षकाणाम् अनुशासनं वर्तते। यदि एतत् अनुशासनं शिक्षकैः न परिपाल्यते, अर्थात ईश्वरेण तावत् सर्वं व्याप्तम् एतत् जगत् वर्तते। अतः ईश्वर सत्ता अस्माभिः स्वीकरणीया। अस्माकीना सत्ता कदापि नास्ति। अस्माकं सत्ता ईश्वर हस्ते वर्तते। अतः ईश्वरेणैव तावत् व्याप्तम् एतत् जगत् वर्तते। एतादृशी बुद्धि यदि प्रत्येकं मानवेन अद्य विधीयते तर्हि कुत्र असदाचारः, कुत्र भ्रष्टाचारः, कुत्र भेदभावः, कुत्र पक्षपातः तावत्, कुत्र अविवेकः, कुत्र घृणा, कुत्र वैमत्यं, कुत्र वा वैषम्यं, कदापि तिस् एकस्यैव परमात्मनः सन्ततिरूपाः वयं वर्तामहे। एतादृशी तेनैव गीतायाम् उक्तम् अध्यात्म विद्या विद्यानां सर्वासु विद्यासु अध्यात्म विद्या तावत् एव प्रधाना वर्तते। अध्यात्म विद्यां विना भारतस्य कल्याणं कदापि भवितुं नार्हति। अतः अध्यात्म शास्त्रं यदि अस्माभिः स्वीक्रियते वेदादि अध्ययनं, तदा तावत् अस्माकं देशे ये तावत् अद्य भ्रष्टाचारिणः तावत् पापाचारिणः जनाः वर्तन्ते ते नूनम् ईश्वर सत्तया तावत् अधीनाः यदा भविष्यन्ति, ईश्वरं ते मन्स्यन्ते, ईश्वरमेव तावत् ते प्रमुख साधकत्वेन मन्स्यन्ते, तदा तेषां हृदि कोऽपि विकारः तावत् न समायास्यति, किमपि वैमत्यं न समायास्यति, भेदभावः न समायास्य, अयं मदीयः सः परकीयः, एतादृशी बुद्धिरेव न समायास्यति। तदर्थम् अस्माकं अद्वैत वेदांतादि शास्त्राणि तावत् तस्मादेव अस्माभिः अध्येतव्यानि सन्ति। तानि हृदये निवेशनीयानि सन्ति, हृदये स्थापनीयानि सन्ति। तदैव तावत् अस्माकं सर्वेषां कल्याणं भवितुमर्हति। संस्कृत भाषैव तावत् विश्व शांति काम्यते। संस्कृत भाषैव तावत् विश्व शांति संदेशाः, विश्व प्रार्थना गीतानि तावत् प्रसार्यन्ते। संस्कृत भाषैव एका एतादृशी भाषा वर्तते या तावत् एकस्य प्रदेशस्य अथवा एकस्याः जातेः, एकस्य देशस्य, एकस्य कस्यापि वर्गस्य तावत् कल्याणं न साधयति, परञ्च तावत् संपूर्ण विश्वस्य तावत् कल्याणं साधयति। अत्रोक्तं न त्वहं कामये राज्यं न स्वर्गं न पुनर्भवं कामये दुःख तप्तानां प्राणिनां आर्तिनाशनम्। अरे मम दुःखं दूरी भवतु, मम प्रतिवेशी तावत् कश्चित् दुःखी भवतु, तर्हि यदि सा दुःखी अस्ति न तर्हि अहं सुखी नास्मि।
यदि अहम दुखी अस्मि तर्हि मम प्रतिवेशी तावत् सुखी नास्ति। अतः अन्यस्य दुःखम आत्मना भावनीयम अद्य, अन्यस्य तावत् सुखम भावनीयम। यदि अहम दुखी अस्मि अन्य सुखी अस्ति तर्हि भवान् अपि तस्य सुखम तावत् अनुभवतु। यत् मम परकीय मम प्रतिवेशी सुखी अस्ति तर्हि अहमेव सुखी अस्मि। एवं तावत् भावना संस्कृत साहित्ये वर्ते। सुखे सुखाधिकान् पश्येत्, दुःखे पश्येत् दुःखाधिकान्, हितोपदेशे उक्तमस्ति। अतः सर्वेषां सुखे सुख भावना निधेया, सर्वेषां अन्येषां दुखे दुख भावना निधेया। एतादृशी तावत् या विश्व शांति प्रार्थना, विश्व सुख कामना संस्कृत साहित्ये वर्ते। मन्ये कस्मिंश्चिदपि तावत् साहित्ये कस्याश्चिदपि भाषायाः साहित्ये तावत् तादृशी भावना न वर्तते। अत्र तु शास्त्रं प्रमाणं महोदय, अत्र शास्त्रं प्रमाणम्, अत्र शास्त्रमेव शिक्षक रूपेण वर्तते। अत्र शिक्षक दिवसत्वेन तावत् शास्त्रं स्मर्यते। तेनैव भगवता कृष्णेन गीतायाम् उच्यते, यः शास्त्र विधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। परां गतिम्। तर्हि विचारयन्तु भवन्तः। तेनैव उक्तम् अथ शब्दानुशासनम् अथ योगानुशासनम्। अरे अनुशासनम् अर्थात अत्र योगेनैव समस्तं जगत् तावत् अनुशास्यते। व्याकरण विद्यैव तावत् भाषा जगत् अनुशास्यते। तर्हि अत्र शासनं वर्तते, अर्थात शासकं वर्तते संस्कृत साहित्यं, शासनं वर्तते संस्कृत साहित्यं। तावत् केनापि न शास्यते, अपितु अस्याः एव भाषायाः वाङ्मयेन तावत् सम्पूर्णं वाङ्मयं शास्यते। एवं शिक्षक रूपेण शिक्षक दिवसे तावत् यदि संस्कृतानुशासनं विश्व साहित्येन अद्य स्वीक्रियते, विश्व नायकैः अद्य स्वीक्रियते महोदयाः, तदा अद्य कुटिल नीतयः, अद्य युद्ध तत्र परमाणु मिसाइलास्त्र प्रक्षेपणवादः यः चलति, येन तावत् नैके देशाः धूलिशात् भवन्ति। साम्प्रतं भवन्तः पश्यन्त्येव, यदि संस्कृत साहित्य भावना अंगीकृता स्यात् प्रत्येकं मानवेन, तदा तावत् नूनमेव अहं कथयामि विश्व शान्तिः, विश्व बन्धुत्वं, विश्वैक्यं च तावत् सौकर्येण अस्माभिः साधयितुं शक्यते। अतः अहं तु इदमेव कथयामि यथा राज्ञः रन्तिदेवस्य तावत् कामना श्रीमद्भागवते वर्तते। तत्पद्यं स्मृतिपथं समायातं। नश्यन्तु दुःखानि जगत्यपेतु लोभादिकाः दोषगणाः प्रजाभ्यः यथात्मनि भ्रातरि चात्मजेवा तथा नरस्यास्तु जनेऽपि भावः। पश्यन्तु, राजा कथयति, अहं मोक्षं न कामये, मोक्षस् मम एकाकिनः राज्ञः तावत् मोक्षः न भवतु। कथम्? अरे अहं मोक्षम् आदाय गमिष्यामि एकाकी, और अन्ये मम भ्रातरः अत्र तावत् दुःखम् अनुभवन्ति, ते दुःखपीडिताः सन्ति। अहं तावत् कालं तावत् मोक्षं प्राप्तुं नेहे यावत् तावत् सम्पूर्णस्यापि जनस्य सम्पूर्णायाः तावत् प्रजायाः दुःखापशरणं न भवेत्। तर्हि अहं पुनर्जन्म कामये, पुनर्जन्म गृहीत्वा अहं संसार प्राणिनां तावत् दुःखं हर्तुम् इच्छामि। एतादृशी कामना संस्कृत साहित्यस्य वर्तते। संस्कृत साहित्यं मनागपि तावत् कस्यापि दुःखं द्रष्टुं नार्हति। अतः संस्कृत साहित्यस्य या भावना वर्तते, सैव भावना यदि कदाचित् स्यात् अद्य, तर्हि अहं कथयामि यत् संसारे अद्य ये कलहाः, विवादाः, भूमि विवादाः चलन्ति। भवन्तः जानन्ति तत्र किम कोरिया और क्या है वो कोरिया क्रोन, क्या नाम अरे वो तत्र किम रूस, रूस देशस्य युद्धं प्रचलति तत्र। एवं च तत्र चीन देशः
आम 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 चीन देशः अपि तावत् अनेकेषु देशेषु प्रहरति साम्प्रतम्। मम अत्र भूमिः अस्ति, लद्दाखे मम भूमिरस्ति, अरुणाचले मम भूमिरस्ति, तावत् एवं लघुष्वपि देशेषु तावत् आक्रमते कः चीन देशः। एतादृशी दुर्बुद्धि, एतादृशी क्षुद्र भावना तावत् संस्कृत साहित्ये कदापि स्वीकृता नास्ति। उदारचरितानां तु वसुधैव कुटुम्बकम्, अत्र तु वसुधैव कुटुम्बकम् इति उद्घोष्यते। अत्र केवलं भारतस्यैव कल्याणं संस्कृत साहित्ये नास्ति, अपि सम्पूर्ण विश्वस्य कल्याण कामना संस्कृत साहित्ये विहिता अस्ति। अतः अहं तु कथयामि यत् संस्कृत साहित्यस्य यदि भावना अस्माभिः तावत् गृह्यते तदा नूनमेव तावत् विश्व शान्तिः अद्य अस्माभिः कर्तुं शक्यते। अतः संस्कृत साहित्यस्यैव भावना अद्य यदि अस्माभिः गृह्यते, यथा उक्तं यस्मिन् सर्वाणि भूतानि आत्मैवा भूत बीजानतः तत्र को मोहः कः शोकः एकत्वम् अनुपश्यता। यदि भवद्भिः सर्वेषु जनेषु एकत्वं स्थाप्यते तत्र तावत् कोऽपि किमपि दुःखं न भवति, तत्र मोहोऽपि तावत् न जायते। अतः यस्मिन् जीवति जीवन्ति बहुवा सोत्र जीवतु बयांसि किं न कुर्वन्ति चञ्चुवा सोदरपूर्णम्। भवन्तः जानन्ति, अरे यदि भवादृशे जने जीवति तावत् अनेके जनाः जीवन्ति भवतां माध्यमेन, भवतां उपकारेण, भवतां सहयोगेन तस्य जनस्य अत्र जीवितुम् अधिकारः अस्ति। स जनः अत्र जीवतु। केवलं काकयो तावत् काकः तावत् भोजनं कृत्वा तत्र स्वीय मुदरं बिभर्ति, काकोऽपि बिभर्ति सोदरं, तर्हि भवानपि बिभर्ति काकवत्। अतः यदि भवान् सोपकारेण सह स्वसुखेन सह परसुखं कामयते, परस्मै किंचित् ददाति, दानं ददाति, सहयोगं करोति, तदा तावत् तस्य जीवनं सफलं भवति। तत्रोक्तं कठोपनिषदि न वित्तेन तर्पणीयो मनुष्यः। विचारयन्तु भवन्तः, धनेन कदापि भवान् तृप्तः भवितुं नार्हति, धनमात्रेण। अतः वित्तेन तावत् आत्मज्ञानेनैव तावत् भवान् तृप्तः भवितुम् अर्हति इत्युक्तम् अस्ति। तर्हि एवं अस्माभिः एकत्र संस्कृत नाटके उक्तम् अस्ति, विदूषकेन उक्तम्, अरे भवतां बहूनि कर्तव्यानि सन्ति, भवद्भिः अनेकानि कार्याणि साधनीयानि सन्ति, भवन्तः तावत् अत्रैव तिष्ठन्तु, वनवासं न कुर्वन्तु, वनं न गच्छन्तु। तदा स राजा कथयति, न्याय्ये वर्तमनि योजिताः प्रकृतयः सन्तः सुखं स्थापिताः, नीतो बन्धुजनस्तथात्मसमतां राज्यस्य रक्षा कृता। एवं तावत् सा कथयति, अरे दत्तो दत्त मनोरथाधिक फला कर्म कल्पद्रुमोप्यर्थिने किं कर्तव्यमतः परम कथय वा यत्ते स्थितं चेतसि। राजा कथयति यत् तावत् मया न्याय मार्गेण धनोपार्जनं कृतमस्ति, मया न्याय मार्गेण सर्वे जनाः तावत् उपस्थापिताः स्वीय राज्ये, एकोऽपि जनः अन्यायं नाचरति इति राजा उद्घोषयति। पश्य विदूषक एकोऽपि जनः तावत् अन्यायं नाचरति, सर्वे तावत् धर्म मार्गिणः वर्तन्ते, सर्वे सुखिनः सन्ति। मम समीपे कल्पवृक्षः अपि आसीत्। राजा कथयति, सोऽपि कल्पवृक्षः मया याचकेभ्यः दानस्वरूपेण तावत् प्रदत्तः वर्तते, सर्वे सुखिनः सन्ति। मम बन्धवः ये सन्ति, भ्रातरः सन्ति, तेऽपि तावत् मया स्वकीयेन समं तावत् ते नीताः प्रापिताः। यथा अहं तावत् उच्च पदे वर्ते तथैव मम भ्रातरः अपि तावत् उच्च पदेषु तावत् वर्तन्ते। तर्हि अद्य तु साम्प्रतं तावत् ईर्ष्या राग द्वेषादयः विचरन्ति। ते तावत् तद्वशीभूतः जनः केवलम् आत्मन्येव व्याप्रियते, अन्येषां हितं न साधयति, अन्येषां हित साधने नैव भवतां हितं तावत् भवितुमर्हति इति संस्कृत शिक्षायाः तावत् विशिष्टः कश्चन सन्देशः वर्तते। अतः परहित साधने नैव तावत् आत्महितं भवति।
यदि आत्महितं भवद्भिः संसाध्यते परहितं न दृश्यते भवद्भिः कथंचिदपि तर्हि भवतामपि तावत् हितं भवितुं नार्हति। अन्येषां सर्वेषां जनानां तावत् हितानि यदि भवद्भिः क्रियन्ते तदा तावत् तत्र भवितुमर्हति भवतां कल्याणं। तर्हि संस्कृत साहित्ये एवं रूपेण तावत् यदि भवद्भिः तत्र यत्र तु उक्तमस्ति यज्ञ दान तपांसीह, देखिए आप, पुरुषस्य न भूतये भवन्ति यः सदाचारं समुल्लंघ्य प्रवर्तते। यदि सदाचारम क्राम्यति, यदि सदाचारम अतिक्रमते भवान तर्हि यज्ञ विधानम दानम एवं च कृतं तपः फलानि न ददति। अतः सदाचारस्य प्राधान्यम अस्माकं संस्कृत शिक्षायां तावत् प्राधान्येन वर्तते। अतः सदाचार नित्यता अनित्यता बोधः अपि अद्य आवश्यकः। वयम् अनित्यं वस्तु नित्यमेव मन्यामहे और नित्यं वस्तु यद् वर्तते तत् अनित्यं वयं मन्यामहे। मायया एवं तावत् आकृष्टाः वयम् अत्र वर्तामहे यत् तावत् तत्र अनित्यमपि वस्तु नित्यमेव वयं तावत् मन्यामहे। तर्हि तत्रोक्तम् एकत्र नाटके क्रोडीकरोति प्रथमं यदा जातमनित्यता धात्रीव जननी पश्चात् तदा शोकस्य कः क्रमः। यदा बालकस्य जन्म भवति, शिशोः जन्म भवति चिकित्सालये, तर्हि माता पूर्वं स्वहस्ते पुत्रं न तावत् स्थापयति। माता तु तावत् अचेतना भवति। तत्र तावत् धात्री सहायिका या भवति, दायी धात्री सहायिका एव भवति, तस्याः हस्ते सा पुत्रः तावत् अनित्यतामयः पुत्रः समायाति। तर्हि ये धात्री व जननी पश्चात् तदा शोकस्य का क्रमः। तदा अस्माभिः कस्याश्चिदपि तावत् हानेः कृते, कस्यचिदपि दुःखस्य कृते, क्षतये तावत् अस्माभिः शोकः न करणीयः, कदापि न। यतोहि अनित्यमिदं जगत्, अनित्यमेव वस्तु वर्तते। अतः तत्र नित्यतायाः अपि तावत् नित्यतायाः अनित्यतायाश्च यदि विवेकः सम्यक् रूपेण अस्माभिः विधीयते तदा एतादृशी तावत् महती काचन आसक्तिः अस्माकं संसारे न भवेत् इति मम तात्पर्यं वर्तते। अतः अहं तु कथयामि यत् अद्य संस्कृत साहित्यस्य ये विशिष्टाः सन्देशाः वर्तन्ते तावत् सदाचार पालनं, प्राणिनाम् उपकारः, तेषां दुःखहरणं, एवं च जीवात्म परमात्मनो रैक्यम्, अध्यात्म विद्या संसाधनम्, एवं च निज राष्ट्रस्य विकासाय, निज राष्ट्रस्य रक्षायै प्राणार्पणं बलिदानं तावत् यदि भवति तदाहं कथयामि यत् तावत् अस्माकं शिक्षक दिवसः तदा तावत् कदाचित् साफल्यं प्राप्तुम् अर्हति। तर्हि एतादृश्यां परिस्थितौ तावत् अस्माभिः एतत् विचारणीयं यत् अस्माकं शरीरं बहुमूल्यम् अस्ति। शरीरं सहर्गं नास्ति, शरीरं अल्पं नास्ति। अरे अत्यन्तं महत्वपूर्णं वस्तु अस्ति अस्माकं शरीरम्। अनेन शरीरेण साकं मम प्रेम अस्ति। अहं स्वशरीरं कदापि त्यक्तुं नेच्छामि। आम्, कथं, कस्मात्? यतोहि धर्मार्थ काम मोक्षाणां, धर्मार्थ काम मोक्षाणां शरीरं साधनं चेत्। धर्मार्थ काम मोक्षाणां तावत् प्राप्ते साधन भूतं शरीरम् एव वर्तते। यदि शरीरं न स्यात्, इन्द्रियाणि न स्युः, तर्हि कथं तावत् मोक्ष प्राप्तिः भवेत्। अतः शरीर रक्षा अपि तावत् अस्माकं प्रमुख धर्मः कश्चन वर्तते। महता तत्प्रयत्नेन शरीरमिह पालयेत्। अर्थात् अस्माभिः तावत् महता प्रयत्नेन स्वकीयं शरीरम् अवश्यमेव तावत् संरक्षणीयम्। अतः अस्माकं ये अग्रजाः, ये ज्येष्ठाः, विद्वांसः, प्रेष्ठाः, महापुरुषाः, ऋषयः, तावत् राजर्षयः, ब्रह्मर्षयः ये अभवन्, तेषां मार्गाः, तेषां तैः प्रदत्ता शिक्षा कदापि अस्माभिः तावत् न त्यक्तव्या, न हेया,
इति अस्माभिः तावत् अस्माकं ते याज्ञवल्क्य मनुप्रभृतयः एव शिक्षकाः शङ्कराचार्याः अस्माकं प्रधानाः शिक्षकाः वर्तन्ते। अस्माकं स्वामी कर्पात्रिणः वाराणस्यां ये समभवन् तेपि अस्माकं तावत् प्रधानाः शिक्षकाः वर्तन्ते। ते एव अस्माभिः वस्तुतः शिक्षकाः सन्ति। पुनश्च तावत् ये अस्माकं राष्ट्रभक्ताः अभवन्, यैस्तावत् स्वीय संस्कृत शिक्षा कृते तावत् संस्कृत शिक्षायाः परिपोषणं कृतं। संस्कृत शिक्षा तावत् हृदयेन अङ्गीकृता, केनापि संस्कृत शिक्षायाः तावत् तिरस्कारः न कृतः अद्यावधि महोदय। यतोहि अत्रैव सर्वमपि तावत् काव्यं नाटकं वेदांगानि षड्दर्शनानि जो शिक्षांगानि अत्र सर्व अर्थशास्त्रं कामशास्त्रम् आयुर्वेद शास्त्रं तावत् काव्यं महाकाव्यं शिल्पशास्त्रं सर्वमपि तावत् जीवनोपयोगि तावत् शास्त्रम् अत्रैव संस्कृत साहित्ये वर्तते। अतः सर्वेषां भाषा वाङ्मयानां स्रोतोभूतं साहित्यं तावत् संस्कृत साहित्यं यो तत्र भवद्भिस्तावत् स्वीकार्यम् इति मया। अतः अस्यां परिस्थितौ अद्य बालगंगाधर तिलक, भगत सिंह एवं च महात्मा गांधी, सुभाष चंद्र बोस, चंद्रशेखर आजाद, लाल बहादुर शास्त्री एवं च तावत् ये आत्म बलिदानम राष्ट्र रक्षायै तावत् अकुर्वन्। तथैव शिक्षा क्षेत्रे डॉक्टर सर्वपल्ली राधाकृष्णन महोदयः, डॉक्टर राजेंद्र प्रसादः प्रथमे राष्ट्रपतयः, मदन मोहन मालवीयः काशी हिंदू विश्वविद्यालय संस्थापकाः, तथैव समाज सुधारे रामकृष्ण परमहंसः, विनोबा भावे महोदयाः एवं च स्वामी विवेकानन्दाः, ये अन्येपि तावत् आधुनिके युगे तावत् तथैव संस्कृत साधकाः अभवन्। अस्माकं तावत् यथा सुरति नारायण मणि त्रिपाठी महोदयाः, पट्टाभिराम शास्त्रिणः, बद्रीनाथ शुक्ल महोदयाः अभवन्। तथैव राम प्रसाद त्रिपाठी महोदयाः वैयाकरणाः अभवन्। एवं च देवस्वरूप मिश्र महोदयाः तत्र अभवन्। साम्प्रतमेव प्रातः स्मरणीयाः दिवंगताः वैयाकरणाः तावत् रामयत्न शुक्ल महोदयाः, साम्प्रतं विद्यमानाः वशिष्ठ त्रिपाठी महोदयाः ये अभवन्। तथैव साहित्य विद्या क्षेत्रे तावत् रेवा प्रसाद द्विवेदिनः, तत्र व्याकरणेपि तावत् भागीरथ प्रसाद त्रिपाठिनः वागीशास्त्रिणः ये अभवन्। शिवजी उपाध्याय महोदयाः साहित्य क्षेत्रे, अनेके अमरनाथ पांडेय महोदयाः अपि, तत्र प्रभुनाथ द्विवेदिनः अपि, एवं च तत्र नवदेहल्यां मंडन मिश्राः, वाचस्पति उपाध्यायाः ये समभवन्। तथैव तत्र रामजी उपाध्याय महोदयाः सागर विश्वविद्यालये ये आसन्। एवं च अनेके तावत् केषां अहम् अत्र नाम गृह्णामि। साम्प्रतमपि तावत् अभिराज राजेंद्र मिश्र महोदयाः वर्तन्ते, राधावल्लभ त्रिपाठी महोदयाः अपि तथैव वर्तन्ते। ये तावत् संस्कृत साहित्य तपश्चर्यां सम्यक रूपेण तावत् साधयन्ति। एवं च अनुदिनं तावत् नवीनं शोधजातं किमपि तावत् आविष्कुर्वन्ति। कविता संस्कृत कविता क्षेत्रे तावत् राजेंद्र प्रसाद और अभिराज राजेंद्र मिश्रैः तावत् नैकाः नवीनाः विधाः कश्चन आरब्धाः सन्ति। तेपि अस्माभिः अद्य नूनं तावत् प्रणम्यन्ते प्रणम्यन्ते सश्रद्धं। साम्प्रतमपि नवीनाः अपि तेष्वेव पंडित वासुदेव द्विवेदी शास्त्रिणः कदापि न विस्मरणीयाः सार्वभौम संस्कृत प्रचार संस्थान प्रचारकाः। ये तावत् संपूर्ण भारते संस्कृत भाषायाः सरल विधिना प्रचारः कृता वर्तते। बलदेव उपाध्याय महोदयाः संस्कृत साहित्य इतिहास क्षेत्रे, एवं च बलदेव उपाध्याय महोदयाः अपि अस्माभिः संस्मरणीयाः सदा। तेषां साहित्यं, तेषां इतिहास लेखनादिकम् अद्य सर्वत्र तावत् प्रवर्तते। अनेके तथा विधाः तावत् विद्वांसाः साम्प्रतं नवीनाः अपि तावत् केचन कवयः वर्तन्ते। ये स्व क्षेत्रे
साम्प्रतं संस्कृत कार्यक्रमान् आयोजयन्ति, संस्कृत कवि सम्मेलनं, कवि समवायादि केषां केषाम् अहम् अत्र नाम गृह्णामि, अनेकेषां नाम स्मृतिपथं समायात्, तथापि सम्भूय मया ते सर्वे तावत् वर्धाप्यन्ते, यत् ते सर्वत्र संस्कृत भाषायाः तत्साहित्यस्य च प्रचारे प्रसारे संलग्नाः सन्ति। अरे तथैव तावत् वैदिक गण प्रतिनिधिः अस्माकं देशराज शर्मा वत्सः लघु तावत् वयाः सन्नपि तावत् अनेकेषां विदुषां तावत् काव्यानि महाकाव्यानि प्रकाशयति। विद्यार्थी सन्नपि तावत् नैकानि काव्यानि तेन सम्पादितानि सन्ति। नैके कार्यक्रमाः तावत् वैदिक गण प्रतिनिधि द्वारा तावत् समायोजिताः। भारतस्य प्रत्येकं प्रदेशे वैदिक गण प्रतिनिधयः तावत् विराजन्ते तमाम। तर्हि मया नूनं तावत् वर्धाप्यते एवं च धन्यतया सभाज्यते डॉक्टर श्री देशराज शर्मा वत्सः, यद् भवान् सर्वदा तावत् शतायुः ससुखं तावत् एवमेव संस्कृत विद्यां समाराधनोतु, संस्कृत विद्यां भवान् तनोतु, सम्यक रूपेण वर्धयेत्, स्वस्थः सन् तावत् एवमेव अधिमंचम वैदिक गणे तत्र विद्वद्वरान् आकारम् आह्वानं तावत् एवं विधान कार्यक्रमान् भवान् सर्वदा संसाधयेत्, तत्र साफल्यं तावत् प्राप्नुयात्। एवं अन्येपि ये विद्वांसः संस्कृत क्षेत्रे विविध विद्या क्षेत्रे तावत् परिश्रमेण कार्यरताः सन्ति, विद्यां पाठयन्ति, शिक्षकाः अद्य भवन्ति, एवं च केचित् भविष्यन्त्यपि। तेभ्यः सर्वेभ्यः विद्वद्भ्यः शिक्षकेभ्यः समुपस्थितेभ्यः साहित्यकारेभ्यः मया तावत् सस्नेहं तावत् वर्धापनं शिक्षक दिवसस्य तत्र प्रदीयते। एवं च संस्कृत विश्व संस्कृत दिवसस्य संस्कृत सप्ताहस्य तावत् ये आयोजकाः संयोजकाः ये भवन्ति तेभ्योऽपि सर्वेभ्यः विद्वद्भ्यः संस्कृतानुरागिभ्यः मया तावत् सम्यक् रूपेण हृदयेन तावत् वर्धापनानि ज्ञाप्यन्ते प्रदीयन्ते च। एतावता एव मया तावत् किंचित् वचः प्रस्तूय तत्र भवत्सु स्वप्रणामं तावत् निवेद्य विरम्यते, नमस्क्रियते, प्रणम्यते चापि। नमो नमः। भवतां सदुपदेशैः वयं सर्वेपि भवताम् अन्तेवासिनः परिपूताः जाताः। गीतायाः वचनं स्मरामि, न हि ज्ञानेन सदृशं विद्यते। पवित्रतमं यदि वस्तु वर्तते तत् ज्ञानमेव। तत्तु ज्ञानम् अस्माकं परम्परायां संस्कृतं विहाय भवितुमेव नार्हति। आचारहीना अस्माकं या संस्कृतिः सा आचारहीना न पुनन्ति वेदाः इत्यादि सर्वमपि अस्मान् आचारहीनं न पुनन्ति वेदाः एवमेवम् इत्यादि सर्वमपि अस्मान् बोधितवन्तः, कृपापूर्वकं बोधितवन्तः। एतदर्थं भवतां पौनः पुण्येन कृतज्ञताम् आविष्करोमि। एवं अन्ते तत्र शान्तिपाठेन अस्य सत्रस्य समापनं विधीयते। आम्। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। अन्यथा ज्ञापनम् अरे न भवति।